भद्रं कर्णेभिः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षवीर्यजत्रा भद्रं पश्येमाक्षवीर्यजत्रा स्थिररङ्गे स्तुवासन् स्थिररङ्गे वसुवासन् तनूवीरद्वेषेम देवहितं यदायु ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न उषा विश्ववेदा स्वस्ति न उषा विश्ववेदा स्वस्ति न स्पार्शो अरिष्टनेमिः स्वस्ति न साक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्दधातु हरि ओम हरि ओम नमस्ते नमस्ते गणपते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं तं वच्मि तं वच्मि सत्यं वच्मि सत्यं वच्मि अवत्वमाम अवत्माम अववक्तारम् अवक्तारम् अवश्रोतारम् अवश्रोतारम् अवदातारम् अवदातारम् अवधातारम् अवदातारम् अवानुचानमवशिष्यम् अवानुचानमवशिष्यम् अवपश्चातात् अवपश्चातात् अवपुरस्तात् अवपुरस्तात् अवोत्तरातात् अवोत्तरातात् अवदक्षिणातात् अवदक्षिणातात् अवचोर्ध्वातात् अवचोर्ध्वातात् अवाधरातात् अवाधरातात् सर्वतो मां सर्वतो मां पाहि पाहि समन्तात् पाहि पाहि समन्तात् त्वं वाङ्म्यास्त्वं चिन्मयः त्वं वाङ्म्यास्तं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदं ततो जायते सर्वं जगदं तत्तस्तिष्ठति सर्वं जगदं तत्तिष्ठति सर्वं जगदं वैलयिष्यति सर्वं जगदिदं वेलमिति सर्वं जगदं वै प्रत्येति सर्वं जगदिदं वेलमिति त्वं भूमिरापो नलो नीलो नभः त्वं भूमिरापो नलो त्वं चत्वारि वाक्पदानि त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वं रुद्रस्त्वं इन्द्रस्त्वं आग्नेयस्त्वं वायुस्त्वं आग्नेयस्त्वं वायुस्त्वं
सूर्यस्त्वं चन्द्रमास्त्वं सूर्यस्तं चन्द्रमासं ब्रह्म भूर्भुवस्वरो ब्रह्माभूर्भुवस्वरो गणादिमपुरभूषाय गणादीयपुरभूषाय वर्णादिं तदनन्तरं वर्णादिं तदनन्तरम् अनुस्वरः परतरः अनुस्वरवरतरः अर्धेन तुलसितं तारेण उदम् आदेर्लसितं वारेण नितरम् एतत्तत्त्वमनुरूपम् एतदर्थमनुस्वरूपम् ककारः पूर्वरूपम् ककारः पूर्वरूपम् आकारो मध्यं रूपम् आकारो मध्यरूपम् अनुस्वार शान्तरूपम् अनुस्वारं शान्तरूपम् बिन्दुरुक्तरूपम् बिन्दुरुक्तरूपम् नादः सन्दनं नादः सन्दनं सहिता सन्धिः सरिता सन्धिः सैषा गणेशविद्या सैषा गणेशविद्या गणकऋषिः गणकऋषिः निच्युतगायत्री छन्दः निच्युतगायत्री छन्दः गणपतिर्देवता गणपतिर्देवता ॐ गं गणपते नमः गं गणपते नमः एकदन्ताय विद्महे एकदन्ताय विद्महे वक्रतुण्डाय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तम् एकदन्तं चतुर्हस्तं पाशमुकुशधारिणं पाशमुकुशधारणं रदं चं वरदं हस्तो बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूप कर्णकं रक्तवासं रक्तगन्धानुयुक्ताङ्गं रक्तपूर्वे सूजितं भक्तानुकम्पितं देवं भक्तानुकम्पितं देवं जगत्कारणमच्युतं जगत्कारणमच्युतम् अविरभूतं च सृष्ट्यादौ अविरभूतं च सुदानौ प्रकृते पुरुषात् परम् पुरुषात्परम् एवं ध्यायति यो नित्यम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः योगी योगिनां वरः नमो प्रातपते नमो गणपते नमो गणपते नमो गणपते नमः प्रमथपते नमः प्रमथपते नमस्ते अस्तु नमस्ते अस्तु लम्बोदराय एकदन्ताय लम्बोदराय एकदन्ताय विघ्ननाशिने शिवस्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमः श्रीवरदमूर्ते नमः एतद अतरशीशं योजिते स ब्रह्म भूयाय कल्पते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते सर्वविघ्नैर्वादते स सर्वत्र सुखमेदते सर्वत्र सुखमेदते सर्वमहापापात् प्रमुच्यते सायं यानो दिवसकृतं सायं यानो दिवसकृतं पापं नाशयति पापं नाशयति प्रातर्ध्यानो प्रातर्ध्यानो रात्रियुतं पापं नाशयति रात्रियुतं पापं नाशयति सायं प्रतः प्रयुञ्जानो सायं प्रतः प्रयुञ्जानो अपापो भवति अपापो भवति सर्वत्राध्यानो सर्वत्र ध्यानो अपविघ्नो भवति अपवित्रो भवति धर्मार्थकाममोक्षं धर्मार्थकामोक्षं च विदन्ति च विदन्ति इदम् अथर्वशीर्षम् इदम् अथर्वशीर्षम् मशिष्याय देयम् अशिष्याय देयम् यो यदि मोहात् दास्यति यो यदि मोहात् दास्यति स पाप्या न भवति स
सभाव्यान् भवति सहस्रावर्तनात् सहस्रावर्तनात् यं यं कामदिते यं यं कामते तं तं अनेन साधेत तं तं अनेन साधेत अनेन गणपति अभिचिन्तति अनेन गणपते अभिष्ठितति स वाग्मी भवति सवाग्मी भवति चतुर्था मनःशरणजपति चतुर्था मनश्शरणजपति स विद्यावान् भवति स विद्यावान् भवति इति अथवर्णवाक्यम् इति अथर्वणवाक्यम् ब्रह्माद्यावर्णं विद्यात् ब्रह्माद्यावरणं विद्यात् न विनेति कदाचनेति न विनेति कदाचनेति यो पूर्वां पूर्यैर्यजति यो दुर्वान् पूरयति स वैश्रवणोपमो भवति स वैष्णवतमो भवति यो लाचैर्यजति यो राजयति स यशोवान् भवति स यशोवान् भवति स मेधावान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति यो मोदकशास्त्रेण यजति स वाञ्छितफलं वाप्नोति स वाञ्छितफलं प्राप्नोति या साचं सनिधिर्यजति